श्रीमद्भागवत दशमस्कंध अथ नवमोऽध्यायः। श्रीशुक उवाच, एकदा गृहदासीषु यशोदानन्दगेहिनी कर्मान्तरनियुक्तासौ निर्ममन्थस्वयं दधि। यानि यानीह गीतानि तद्बालचरितानि च दधि निर्मन्थने काले स्मरन्ती तान्यगायत। क्षौमं वासः पृथुकटितटे बिभ्रती सूत्रनद्धं पुत्रस्नेहस्नुतकुचयुगं जातकं पञ्चसूभ्रुः। रज्ज्वाकर्षश्रमभुजचलत्कङ्कणौ कुण्डले च स्विन्नं वक्त्रं कबरविगलन्मालती निर्ममन्थ। तांस्तन्यकाम आसाद्य मथ्नन्तीं जननीं हरिः गृहीत्वा दधिमन्थानं न्यषेधत्प्रीतिमावहन्। तमङ्कमारूढमपाययत्स्तनं स्नेहस्नुतं सस्मितमीक्षति मुखम्। अतृप्तमुत्सृज्य जवेन साययावुत्सिच्यमाने पयसि त्वधिश्रिते। सञ्जातकोपस्फुरितारुणाधरं सन्दश्य दधिर्दधिमन्थभाजनं। भित्त्वा मृषाश्रुदृशदश्मनारहो जघास हय्यङ्गवमन्तरं गतः। उत्तार्य गोपी सुश्रुतं पयः पुनः प्रविश्य सन्दृश्य च दध्यमत्रकं। भग्नं विलोक्य स्वसुतस्य कर्म तज्जहास तञ्चापि न तत्र पश्यति। उलूखलाङ्घ्रेरुपरि व्यवस्थितं मर्काय कामं ददतं शिचिस्थितम्। हय्यङ्गवं चौर्यविशङ्किते क्षणं निरीक्ष्य पश्चात् सुतमागमच्छनैः। तामात्तयष्टिं प्रसमीक्ष्य सत्वरस्ततो वरुह्यापससारभीतवत्। गोप्यन्वधावन्नयमापयोगिनां क्षमं प्रवेष्टुं तपसेरितं मनः। अन्वञ्चमाना जननी बृहच्चलच्छ्रोणी भराक्रान्तगतिः सुमध्यमा। जवेन विस्रंसितकेशबन्धनच्युतप्रसूनानुगतिः परामृशत्। कृतागसन्तं प्ररुदन्तमक्षिणी कर्षन्तमञ्जन्मषिणी स्वपाणिना। उद्वीक्ष्यमाणं भयविह्वलेक्षणं हस्ते गृहीत्वा भिषयन्त्यवागुरत्। त्यक्त्वा यष्टिं सुतं भीतं विज्ञायार्भकवत्सला येष किल तं बद्धुं दाम्ना तद्वीर्यकोविदा। न चान्तर्न बहिर्यस्य न पूर्वन्नापि चापरं पूर्वापरं बहिश्चान्तर्जगतो यो जगच्च यः। तं मत्वात्मजमव्यक्तं मर्त्यलिङ्गमधोक्षजं गोपिकोलुखले दाम्ना बबन्ध प्राकृतं यथा। तद्दामबध्यमानस्य स्वार्भकस्य कृतागसः द्व्यङ्गुलो नमभुत्तेन सन्दधिन्यच्च गोपिका। यदासीत् तदपि न्यूनं तेनान्यदपि सन्दधे तदपि द्व्यङ्गुलं न्यूनं यदा दत्तबन्धनम्। एवं स्वगेहदामानि यशोदा सन्दधत्यपि गोपीनां सुस्मयन्तीनां स्मयन्ती विस्मिताभवत्। स्वमातुः स्विन्नगात्राया विस्रस्तकबरस्रजः दृष्ट्वा परिश्रमं कृष्णः कृपयासीत् स्वबन्धने। एवं सन्दर्शिता ह्यङ्ग हरिणा भृत्यवश्यता स्ववशेनापि कृष्णेन यस्येदंसेश्वरं वशे। नेमं विरिञ्चौ न भवो न श्रीरप्यङ्गसंश्रया प्रसादं लेभिरे गोपी यत्तत् प्राप विमुक्तिदात्। नायं सुखापो भगवान् देहिनां गोपिकासुतः ज्ञानिनां चात्मभूतानां यथा भक्तिमतामिह। कृष्णस्तु गृहकृत्येषु व्यग्रायां मातरि प्रभुः अद्राक्षीदर्जुनौ पूर्वं गुह्यकौ धनदात्मजौ। पुरा नारदशापेन वृक्षतां प्रापितौ मदात् नलकूबरमणिग्रीवा वितिख्यातौ श्रियान्वितौ।
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे गोपीप्रसादो नाम नवमोऽध्यायः श्रीकृष्णार्पणमस्तु।